श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। कूरनाथपञ्चाशत् श्रीशैललक्ष्मणमुनीश्वरनाब्जयुग्मं श्रेयस्करं तनुभृतामखिलागहन्तु नत्वा करोमि विबुधावलितुष्टयेऽहं कूरादिपस्तुतिमिमां कुशलप्रदात्रीं जय जयति राजश्रीपदाम्बोजयुग्म प्रसृमर मकरन्दस्वाद लुब्धातरंग जय जय कुमते बव्रात हर्यच्च विद्व मणिवर निगमान्तकल्प कूरादिनाथ जयति जगति नैजोद्वेल मेधाविशेषात् अधिगततमबो तमबोधावसवृत्यर्थजालः जनितयति वरेण्यस्वान्तिनिस्सीममोदः श्रितजनपरिरक्षादीक्षितः कूरनाथः जयति हरिपरत्वस्थापनोद्वेलमोदात् उपनिषदुपगूढान् न्यायतोर्थान् विवृवन् अदरितशिवपारप्यातचोलादिराजः शमितविमतवादः शान्तिमान् कूरनाथः भवजलधि निमग्नोद्वारणे बद्धदीक्षः किमु भुवमवतीर्णः श्रीपतिः किन्नु सैन्यत् उत्तशटरि पुरीत्युल्लिख्यमानो महद्भिः जयति गुरुवरेण्यः कूरनाथो महात्मा निरवधि कदयाब्धिनार्यमाविर्भयेत् इह भुवि विमलात्मा कूरनाथो महीयान् विविधविषयन्नक्रग्रामजुष्टं कथं वा भवजलनिधिपूरं निस्तरेर्युर्जनौदाः सुचरितपरिपाकोऽस्मादृशां किन्नु पद्मा कमितुरखिलनेतुः प्रेमसारः कृतात्मा विलसति भुवि कूरेशात्मनोदीर्यमानः जयति विबुधवर्येः कूरनाथः कृपालुः अपह्यत भवतापैः पावनैः प्रेम सान्द्रैः अमृतरसनिदानैः आत्मभाजं कटाक्षैः अनुकूलमुपकुर्वन् शेमुषी शेषतायाः जले दुहितजानेः भ्राजते कूरनाथः कुवलयमोदः कोशभूतः कलानां द्विज पतिरखिलाशाः शोभयन्नैजदाम्ना प्रशमितपरितापः प्राप्य विष्णुपदं तद् विलसति विबुधेड्यः कूरनाथोषधीशः सुजनहृदयपद्मोल्लासमाराद्वितन्वन् कुजनकुवलयानां मेलनं चापि कुर्वन् उदयमधिगतोऽसौ कूरनाथं शपाली दुरिततिमिरजालं देहभाजं हिनस्ति अमृतजननभूमि संश्रितानन्ददायी सकल सुगुणरत्नावसभूः पूर्णसत्त्वः विमतकथकवयैर्नैर्विकैरल्यलङ्गाः स्फुरति भुवि गभीरः कूरनाथामृताब्धिः सदाभिवृद्धिमाश्रितोक्षयो जडाशयोदयो कलङ्कभावभासुरो निराकृतोग्रसङ्गमः विराजमानविग्रहो दिवापि मिन्नसन्निधौ विनाकृतास्तसंश्रयो विभाति कूरराग्वधूः प्रसादमेयिवान् सदा प्रकामवीक्ष विग्रहः प्रबोधमावहन् नृणां प्रणाशयंस्तमस्ततिं सदोत्तरायणान्वितो विमुक्ततामसग्रहः त्रयीमयोत्र कूरराग्वकारो विराजते स्वकीयहृदयाशयालुसारसाक्षकेसरी परीतवाग्झरीबरो विरक्तमुख्यसंश्रयः विशेषशास्त्रयुक्तिभिः विचित्रधातुभिर्युतः विभाति क्रूररान्महीधर पुमर्थसिद्धये यतीश वाक्सुधा झरी सदानुभूतिमत्तदीः त्रयी शिरोर्थपुङ्किताः सुयुक्तिसायकाबली सृजन् कुवादिविद्विष प्रकालयन् गुरोपदे भिषिक्तयेष क्रूरराट् प्रशास्ति वैष्णवीं श्रियं कथाः उन्मुखान् बहून् कपर्दिदुर्मताश्रयान् मुदा कृतागमश्रमान् विदाय वादिनः परान् बुधाधरीकृतिक्षमैः स्वगाक्षरी बरैरसौ बुधाबली समीटितश्च कास्ति कूरभूपतिः विभूतिमहिकीं त्यजन् विमोहदायिनीं वृषं विधातु मुख्यसेविताम् अहन्तयाति दूषितां श्रुतीडितामि नन्दितीं स्वरूपशेमुषीमतां श्रियं समाश्रयान्नसौ विभाति क्रूरभूपतिः मृषामतं विदाय तन्मृषां स्वयुक्तिभिर्जग मृषान् बाधकप्रमाप्रकाशिकाभिरात्मनाम् अनेकतामशेषतां प्रकाशयन् व्यपोहयन् प्रमातु शेखरस्तुः प्रकाशतेऽत्र क्रूरराट् श्रुतिं दृढप्रमाणयन् जगद्वितातरीश्वरे परोक्तमानुमानिकेश्वरन्मदो नयन् जगान्निदानतामपोहयन् विराजते स्वसूक्तिभिः स्वयुक्तिभिः सुधीवरोऽत्र कूरराट्
शिवात् परं नहीति वैलिकेति चोलभूपतेः वचश्रुतेतरनन्तरं तदुत्तरं वचोलिकन् अपाहसन्महीसुरैः ईडितो महीपतिं विभाति क्रूरराङ्गुरुस्स सर्वशास्त्रपारगः यतीश्वरग्रहागतान् भटान् विलोक्य भूपतेः स्वयं त्रिदण्डितां भजन् तदीयरक्षणेच्छया शिलीमुकल्पकीटयोर्नयं सदाष्टशिष्ययोः प्रदर्शयन् स्वचर्यया चकास्ति क्रूरभूपतिः निराकर्तुं मोहं निखिलजनचित्ताश्रयमसौ दयासिन्धु सान्द्रात् निरवधिकविज्ञानविभवात् महीभागे मासे मकरमहिताख्ये समजनि प्रशस्ते हस्तर्चे शुभगुणनिधिः कूरननृपतिः अनादृश्यां ब्रह्मादिभिरपि सुरैरात्मकृतिभिः सदाप्येकाकारम् अनधिगतवृद्धिक्षयकताम् अहन्तामज्ञानां प्रकृतिमनुरूपां मम कृतेः पराकुर्रं क्रूरप्रभुरखिल गुणां विजयते अमोघैरुत्कुलैरनुपदि समुत्तैरनुपमैः कटाक्षैः प्रेमादैः कलिमलमशेषं व्यापनयन् जनानामानन्दं निरवधिकमद्यामपि जनयन् जयत्येष श्रीमान् मम कुलगुरुः कूरनृपतिः अविद्यामाहात्म्यादविदितनिजाकारविभावान् अशेषानुद्वर्तुं भवजलदिग्मग्रान् जनिभृतः असौ कूराधीश स्वयमवतरन् भूरि कृपया नयन्नावं विष्णुं विगततरपन्यां विजयते पलायध्वं वेगात् क्वचन कतकाः काननतले निलीना भूयस्थप्रतिकतकमत्ते बमृगराट् जयी नानातन्त्रप्रवचनचनैः प्रौढवचनैः समेतः शिष्यो गैरटति वसुधां क्रूरनृपतिः श्रुतिश्रेणीचूडाय समुसलमादाय षटजित् वच श्रौणी नित्यानुभवनिरतो जुम्बृतमदः प्रदावन्नभ्येति प्रतिकतकवादाहवरुचिं निरुन्धन् कुरेशद्विरदनृपति बृहितरवैः असारं संसारं बहुतलदुःखाकरमिमं विसृज्य श्रीमन्तं भजत विभुवानन्दभरितम् उदारः सर्वेभ्यो वितरिति जनाः स्वेन समताम् असावित्यत्राप्यानुपदिशति कुरादिपगुरुः विरक्तानामज्ञो विमलचरितो वैदिकवरः विनेता चरणानां विगतमदमोहादिमगुणः असूयान्निर्मुक्तः शमदममुखानन्तसुगुणः सदा श्रोत्रानन्दं कलयति परं क्रूरनृपतिः यदि येच्छापात्रं भजति मनुजः प्रेमपदतां परं पद्मावर्तुं पतितजनचूडामणिरनि यदि आश्रीसुक्तिः निगमान्तार्थविवृतिः स जीयात् कुरेशः सकलशुभसन्तानसरणिः विशुद्धज्ञानाब्धिः विगतममकारः स्वपरयोः विनेता सर्वेषामतिविमलबोधस्य विटुषां विहर्ता श्रीरङ्गिप्रियतमयतीशानपदयो प्रहर्ता सौम्यानां भवति भविनां क्रूरनृपतिः पुराणां पुंसां सरणिमनुयुन् तत्त्वविवृतौ प्रकृत्यात्मेषाणां परमतमपास्यन्ननृततां पराकुर्वन् तत्त्वप्रमितपदयोः जीवतमसोः समिन्दे कुरेश श्रुतिशिखरसान्तानशरणं स्वरूपाभिव्यक्तं श्रुतिशिखरसिद्धामभिदधत् निरूप्यामृत्यैवाखिल तनुभृतां तां च कथयन् तदीयाचार्या सीमां स्वयमपि वितन्वन् यतिपतेः अशेषं कैङ्कर्यं जयति सुमतिः क्रूरनृपतिः निरालम्बं कौतुस्कुतमतमसारं निजवचः प्रपञ्चैः वेदान्तप्रचुरफलितार्थानानुगतैः पराकुर्वन् प्रौढप्रमितिजनकैर्लक्षणमुनैः परिष्कुर्वन् भाष्वं प्रतयति मतं क्रूरनृपतिः प्रबालरुचिराधर स्फुरितचारुमन्दस्मितः प्रकाममधुराक्षैरभिनवैः स्वकुस्मनैः सदा व्यवहरन् कलासमिति सात्विकाग्रेसरान् तनोति बहुविस्मयातिशयचित्रिवान् कुरूपः कथाहवकृतोद्यमान् कलिमलानुलिप्याशयान् तथागतमतानुगान् तदितरान् द्विषद्वादिनः मुदा कृतपरिश्रमान् मुकुलितात्मवाग्जृम्भनान् विदाय विबुधस्ततो जयति क्रूरनाथो गुरुः निराकृतदूरिहितैः निगमसारसन्दर्शिभिः निरस्तदुरितालिभिः निखिलसंशयच्छेदेभिः नितान्तमधुरैः शुभैः निखिलसौख्यसम्पादकैः निजैर्वचनगुम्फनैः जयति क्रूरनाथो गुरुः कलिर्हतभवो भवत्
कलुषजातमन्मूलितं तमश्चरजसां समं विमलयामाप सत्वं पुनः समेत्युपचितिं ऋणामुदयमेति दीवल्लरी महीतलमुपागते महति क्रूरनाथे गुरो दयादिसुगुणाबलिः दनुजवैरिणा स्वामिना नियन्त्रितन्निजाकृति निलयमेत्य क्रूराधिपं प्रतिक्षण विजृम्भिता कृतिरवाप्य लक्ष्यं परं प्रकाशमधिगच्छति प्रतिघातात्मा तुल्याधिकः श्रियप्रतिरुदारधीः श्रुतिगणैककण्ठोद्धितां विहाय परमेशितां भुवि सदात्मना चार्यताम् अवाप्नुवतीर्य तत्समुपलब्धये शिष्यताम् अवापयति भूपतेः विजयतां स क्रूराधिपः वचोभिरनुतेतरः तरैः अखिल जीवातुभिः मुमुक्षजनतामुदे मुररिपोर्महावैभवं सवाष्पनयनं ब्रुवन् सपुलकोद्गमं सादरं समद्विमधुरस्मितो जयति क्रूरपृथ्वीपतिः भवाक्यमरुमेदिनी वलनजाततापापुरान् जनान् हरिकथामृतैः मधुरशीतलैर्जीवयन् तदीयपदशेषतादियमपारमुत्पादयन् विभाति भुवि क्रूरराट् विबुधशङ्खसंसेवितः असद्विरणुपदुत्राम् अनिदमादिवाणी सतीम् अनन्यपदसंश्रिता हरिपदानुशक्तां परं जनार्दनपरत्वदिजनितभावबुद्धाशयैः वचोभिरुपलालयन् जयति क्रूरनाथो गुरुः अनन्तगुणमौक्तिकैः अखिलचेतनामोदकैः अनन्तनयसागरान् स्वयमुपाख्यते शोभनैः अनन्तपदसंश्रितान् विभूषयन् शोभते ह्यनन्तगुणसेवधिर्जयति क्रूरनाथो गुरुः अवाङ्मनसो गोचरामलदयागुणैकास्पदं कुलादिमदभूषितोत्तरणबद्धदीच स्वयं यदीश्वरमगापहं निखिलदेहिनां दर्शयन् विलक्षणजनाश्रितो जयति क्रूरनाथो गुरुः यतीशितुरदधीशतामसाहतोऽपि रङ्गामृतात् स्वकैषममुखैर्गुणैः स्वपदशिष्यतामेयुषः गुरो समुपलब्धया निखिलयापि रङ्गश्रिया यतीशमभिनन्दयन् जयति क्रूरनाथो गुरुः अनर्घविपुलांशुकः सुलसदूर्ध्वपुण्ड्रार्कितः सरोजतुलसीमणिप्रचुरमालिकालाङ्कृतः किरीटकटकादिभिर्विविधभूषणैर्भूषितः समावहति क्रूरराट् अखिललोकनेत्रोत्सवम् महाघर्मकुटोज्ज्वलः स्वरदुदारहारावलिः विलोलमणिकुण्डलोल्लसितपीनगण्डस्थलः विचित्रकुसुमावली कलितदिव्यमालाञ्चितः विभातमधुराकृतिः जयति क्रूरराङ्केदिशः उपारूढे बाणावृतयमधिरुह्यानुदिवसं विचित्रा मन्दोलिं विविधमानिभिः काञ्चनमीयम् अलङ्कुर्वन् वीतिः अनुपदकृता कल्पसुभगाः समिन्दे कूरेशो मकरमहकालेति रुचिरः समास्ताय श्रीमान् निशि भुजाभोग्यमतुलं महायानं ब्रह्म प्रभमखिल भूषाञ्चि ततनुः त्रयी गाथा सक्तेर्निबिडसविदो वैष्णववरैः चरन् श्रीवत्साङ्को जयति विशिखां क्रूरनगरे सताम्बूलैर्गन्धैः कुसुमसहितैर्भक्षनिवहैः गुडागात्रैर्रत्नैरपि निजमहास्वादमहितैः कृतार्थानाथान्वन्निखिलमनुजान् क्रूरनृपतिः स्वजन्मर्चे हस्ते मकरमहकाले विजयतां श्रीमता शुद्धसत्त्वेन दोढार्येण महात्मना 50 कूरनाथस्य स्तोत्रमीरितमुत्तमम् इति कूरनाथ 500 समा